एकदन्तं भक्तानाम् एकदन्तम् उपास्महे। हस्तीन्द्राननमिन्दुचूडमरुणच्छायं त्रिनेत्रान्वितम् आश्लिष्टं प्रियया सपद्मकरया स्वाङ्कस्थया सन्ततम् बीजापूरगदाधनुस्त्रिशिखयुक्चक्राब्जपाशोत्पलव्रीह्यग्रस्वविषाणरत्नकलशान् हस्तैर्वहन्तं भजे। श्री महागणाधिपतये नमः। सर्वेषाम् अस्मिन् सत्रे श्री महागणपतिसहस्रनाम स्तोत्र पारायण नामके सत्रे अद्य पुनः भानुवासरेऽस्मिन् स्वागतम्। वयं ह्यः यान् श्लोकान् दृष्टवन्तः तेषां पुनरावलोकनं कृत्वा ततः अग्रिमान् श्लोकान् पश्यामः। We will just revise the shlokas which we have learnt yesterday and then we will continue. Okay. इत एव खलु 24th चतुर्विंशतितः भ्रूमध्य संस्थितकरो ब्रह्म विद्यामदोत्कटः व्योमनाभिश्रीहृदयो मेरुपृष्ठोर्णवोदरः कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरुर्धस्रजानुकः पातालजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशालिवियत्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारी निवारितः प्रतापी कश्यपसुतो गणपो विष्टपीबली यशस्वी धार्मिकस्वोजाः प्रथमः प्रमथेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदो ज्वालिनीमौलिलालितः नन्दानन्दितपीठश्रीर्भोगदो भोगदाभूषितासनः सकामदायिनी पीठस्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्या नित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः उन्नतप्रपदो गूढगुल्फः संवृतपाष्णिकः पीनजङ्घश्क्लिष्टजानुस्थूलोरुप्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गसव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। एतावतः श्लोकान् वयं दृष्टवन्तः। We have seen these many shlokas yesterday. Today we will continue. Dikshita Siddha सर्पकोटीरकटकः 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 सर्पग्रैवेयकाङ्गदः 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 सर्पकक्ष्योदराबन्धः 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 सर्पराजोत्तरीयकः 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 सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः
सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः। अयं श्लोकः सर्वेषां स्पष्टः इति भाति। यदि कस्यापि नास्ति चेत् कृपया चैट् मध्ये स्थापयन्तु, तस्य उच्चारणं पुनः वयं वक्ष्यामः। अग्रे गच्छामः। रक्तो रक्ताम्बरधरः रक्तो रक्ताम्बरधरः रक्तो रक्ताम्बरधरः रक्तमाल्यविभूषणः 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 रक्ते क्षणो रक्तकरः रक्ते क्षणो रक्तकरः रक्ते क्षणो रक्तकरः रक्तताल्वोष्ठपल्लवः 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 रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्ते क्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः रक्ते क्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः रक्ते क्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। सम्पूर्णं श्लोकं वदामः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्ते क्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्ते क्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्ते क्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। अग्रे गच्छामः। श्वेतश्वेताम्बरधरः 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 श्वेतमाल्यविभूषणः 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 श्वेतातपत्ररुचिरः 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 श्वेतचामरवीजितः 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 श्वेतश्वेताम्बरधरः श्वेतमाल्यविभूषणः
श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरश्वेतचामरवीजितः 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 श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरश्वेतचामरवीजितः श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरश्वेतचामरवीजितः श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरश्वेतचामरवीजितः सर्वावयवसम्पूर्ण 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 सर्वलक्षणलक्षितः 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 सर्वाभरणशोभाढ्यः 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 सर्वशोभासमन्वितः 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 सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः। श्रोतृषु एका प्रार्थना अस्ति उपासकेषु भवतां प्रश्नान् भवन्तः अन्ते पृच्छन्तु। अद्य यान् श्लोकान् पठन्तः स्मः तत्सम्बद्धा यदि जिज्ञासा अस्ति चेत् इदानीं पृच्छन्तु। I request the participants here to ask the question at the end. In case if you have question related to pronunciation of the shlokas which we are reading today, then ask now, or else we will take it at the end. Okay, thank you. Agre gacchama. सर्वमङ्गलमाङ्गल्यः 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 सर्वकारणकारणम् सर्वकारणकारणं सर्वकारणकारणं सर्वदैककरशार्ङ्गी सर्वदैककरशार्ङ्गी सर्वदैककरशार्ङ्गी
बीजापूरी गदाधरः बीजापूरी गदाधरः बीजापूरी गदाधरः अत्र केषाञ्चन क्लेशः स्यात् शार्ङ्गी इति उच्चारणे शार्ङ्गी अंगी कन्नडभाषायाम् अंगी इति उच्यते खलु अंगी शार्ङ्गी शार्ङ्गी इति उच्चारणं भवति सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदैककरः शार्ङ्गी बीजापूरी गदाधरः सर्वदैककरः शार्ङ्गी बीजापूरी गदाधरः सर्वदैककरः शार्ङ्गी बीजापूरी गदाधरः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदैककरः शार्ङ्गी बीजापूरी गदाधरः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदैककरः शार्ङ्गी बीजापूरी गदाधरः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदैककरः शार्ङ्गी बीजापूरी गदाधरः अस्मिन् श्लोके कस्यापि क्लेशः अस्ति वा? यदि अस्ति चेत् हस्तम् उन्नयन्तु, अहं साहाय्यं करिष्यामि उच्चारणे। प्रायः कस्यापि नास्ति। यदि अग्रिमेषु श्लोकेषु यदि कष्टम् अनुभूयते भवन्तः अवश्यं हस्तम् उन्नयन्तु, अहम् अभ्यासं कारयिष्यामि। तस्मिन् विषये संकोचः मास्तु। Please feel free whenever you feel that you are feeling it difficult to chant or pronounce. Please feel free to raise hand. Don't do sankocha. Ahare vyavahare tektalajjas sukhi bhavet. That's what Chanakya says. In case of food and in case of vyavahara, one should not shy. Tektalajjas sukhi bhavet. Only in that case one can be happy. So this is a type of vyavahara which we are doing. We are learning Guru Shishya Vyavahara or the chanting Vyavahara. You are learning chanting, or you are doing the Upasana of Lord Ganesha. You are doing Vyavahara with Lord Ganesha. So in that case, don't shy to ask your questions. Please feel free to raise your hand when you are feeling it difficult to chant. But questions we will take it at the end. Okay, there also please don't shy. Please feel free. Okay. Gregachamaha. इक्षुचापधरशूली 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 चक्रपाणिः सरोजभृत् चक्रपाणिः सरोजभृत् चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली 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 मञ्जरीभृत्स्वदन्तभृत् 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 इक्षुचापधरशूली चक्रपाणिः सरोजभृत् इक्षुचापधरशाली चक्रपाणिः सरोजभृत् इक्षुचापधरशाली चक्रपाणिः शूली इक्षुचापधरशूली चक्रपाणिः सरोजभृत् इक्षुचापधरशूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत्स्वदन्तभृत्
पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् मनोजवर्य अत्र किञ्चित् परिष्कारं कर्तुम् इच्छामि सरोजभृत् इति वक्तव्यम् सरोजभृत् अहं मध्ये कुतः न स्थगितवान् इत्युक्ते भवान् ओघे आसीत् इति कृत्वा तत्र भृत् इति नास्ति वयम् एतत् दाक्षिणात्यः कश्चन प्रभावः ममापि कदाचित् सः दोषः भवति परन्तु मञ्जरीभृत् स्वदन्तभृत् इति स्थगनीयं हलन्तः शब्दः सः भृत् इति वदामः चेत् तत्र प्लुतः भवति यद्यपि दोषः नास्ति गायने यदि गायनादिषु प्लुतः अङ्गीक्रियते अतः श्लोकं वयं गायामः इति कृत्वा दोषः नास्ति परन्तु तेन किं भवति अन्येषां कदाचित् भ्रमः स्यात् अत्र तु अस्ति इति अतः उच्चारणसन्दर्भे वयं तु इत्येव वदामः यदा स्वयं गायामः तदा तु इति वदामः चेदपि दोषः नास्ति अस्तु पुनः एकवारं वदामि वा अवश्यम् अवश्यम् अस्तु इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् भृत् इति वक्तव्यं पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् इक्षुचापधरश्चाली चक्रपाणि शाली द्वितीयपन्तौ इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् समीचीनम् अग्रे गच्छ अयं श्लोकः यः इदानीम् अस्माभिः पठ्यते क्वचित् पुस्तकेषु सः श्लोकः न दृश्यते अतः एव वयम् एतत् ब्राकेट् मध्ये स्थापितवन्तः अयं श्लोकः यः भवद्भिः इदानीं पठिष्यते the shloka which we are going to chant now or pronounce now, that shloka will not find in some texts. So if you don't find this shloka, don't feel that this shloka does not exist. In some texts it is there. So we thought adhikasya adhikam phalam. When you chant more and more words or more and more names of Lord Ganapati, you will get more and more fruits. Adhikasya adhikam phalam. That's what we in Shastra we say. If you do more, you will get more phalam. So we thought that we will add this verse also. Okay. Shubhango lokasarangah. Shubhango lokasarangah. Shubhango lokasarangah. Sutantustantu vardhanah. Sutantustantu vardhanah. Sutantustantu vardhanah. Kiriti kundali hari. Kiriti kundali hari. Kiriti kundali hari. Vanamali shubhangadaha. Vanamali shubhangadaha. Vanamali shubhangadaha. Shubhango lokasarangas sutantustantu vardhanah. Shubhango lokasarangas sutantustantu vardhanah. Shubhango lokasarangas sutantustantu vardhanah.
किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः कल्पवल्लीधरो विश्व कल्पवल्लीधरो विश्व अभयदैककरो वशी अभयदैककरो वशी Here I am splitting this because of the smoothness of chanting. Otherwise it is Vishwabhayadaikakaro. Okay, just for the sake of making it one pada, I have made it Vishwa Abhayadaikakaro Vashi. Akshamaladharo Jnana अक्षमालाधरो ज्ञान मुद्रावान् मुद्गरायुधः मुद्रावान् कल्पवल्लीधरो विश्वाभयदैककरो वशी कल्पवल्लीधरो विश्वाभयदैककरो वशी एकं लघु परिष्कारः वयं यदा उच्चारणं कुर्मः यदि विश्वा इति स्थगयामः तर्हि भयदैककरो वशी इति भविष्यति गणपतिः भयदैककरः नास्ति भयं ददाति सः अभयकरः विश्वाभयदैककरो वशी इति कंटिन्यूटी भवेत् यद्यपि तदेव उक्तवान् स्प्लिट् समये तथा भाति अस्माकं भयदैककरो इति अत एव अभयदैककरो इति कल्पवल्लीधरो विश्वाभयदैककरो वशी कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः पूर्णपात्रीकम्बुधरः पूर्णपात्रीकम्बुधरः विधृतालिसमुद्गकः विधृतालिसमुद्गकः
मातुलिंगधरश्च्यूत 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 कलिकाभृत्कुठारवान् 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 पूर्णपात्रीकम्बुधरो विधृतालिसमुद्गकः पूर्णपात्रीकम्बुधरो विधृतालिसमुद्गकः पूर्णपात्रीकम्बुधरो विधृतालिसमुद्गकः मातुलिंगधरश्च्यूतकलिकाभृत्कुठारवान् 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 पूर्णपात्रीकम्बुधरो विधृतालिसमुद्गकः मातुलिंगधरश्च्यूतकलिकाभृत्कुठारवान् पूर्णपात्रीकम्बुधरो विधृतालिसमुद्गकः मातुलिंगधरश्च्यूतकलिकाभृत्कुठारवान् पूर्णपात्रीकम्बुधरो विधृतालिसमुद्गकः मातुलिंगधरश्च्यूतकलिकाभृत्कुठारवान् अग्रिमं श्लोकः। अत्र पाठभेदः कश्चित् अस्ति। मया तु पाठभेदः एव पठितः विधृताङ्कुशमूलकः इति। अहं यदा स्तोत्रं पठामि तदा पूर्णपात्रीकम्बुधरो विधृताङ्कुशमूलकः इत्येव पठामि। परन्तु एतत् अयं भास्कररायः इति कश्चित् व्याख्याकर्ता गणेशसहस्रनामस्तोत्रस्य व्याख्यानं लिखितवान् अस्ति। तस्मिन् व्याख्याने व्याख्यानं श्लोकरूपकम् अस्ति। Ganesh, there is a Bhaskar Raya Kavi. There is one Kavi called Bhaskar Raya. He wrote the commentary for this Ganesh Sahasranama Stotra. So that commentary, in that book, the text is Vidhrutali Samudgakaha. But when I was reading the text, it was Vidhrutankusha Mulakaha. So both are not wrong. As per grammar, both are correct. So in some text, it is Vidhrutankusha Mulakaha. That is the textual difference which I wanted to show. Agrimam shlokam pashyamah. Mahalakshmi Priyatamaha. Mahalakshmi Priyatamaha. Mahalakshmi Priyatamaha. Siddhalakshmi Manoramaha. Siddhalakshmi Manoramaha. Siddhalakshmi Manoramaha. Kshanamekam. Yamini Varyaya Hastamunnitamasit. किमपि परित्यक्तं वा पूर्वस्मिन् श्लोके दीक्षिते? एकनिमिषम् एतत् 46 श्लोकं त्यक्तमिति मन्ये एतत् 47 46 पठनीयमस्ति क्षन्तव्यः पुष्करस्थः यामिनी वर्य कापि जिज्ञासा अस्ति क्षणमेकं भवतीम् अन्म्यूट् करोमि अहम् वदतु यामिनी वर्य did we miss one sloga? That's what I wanted to ask. Yes, we missed it actually. I am sorry. Now we are taking it. I think it because of that, while pressing the arrow, it jumped. Okay. Thank you. धन्यवादः. धन्यवाद. पुष्करस्थस्वर्णघटी पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरी नाथः
भारती सुन्दरीनाथः भारती सुन्दरीनाथः विनायकरतिप्रियः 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 पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः पुष्करस्तः स्वर्णघटी पूर्णरत्नाभिवर्षकः पुष्करस्तः स्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथो विनायकरतिप्रियः भारती सुन्दरीनाथो विनायकरतिप्रियः भारती सुन्दरीनाथो विनायकरतिप्रियः अत्र केषाञ्चन इयं जिज्ञासा स्यात् पुष्करस्थः स्वर्णघटी इति कुतः अत्र कारणद्वयमस्ति एकं तु पाठभेदं यदि पश्यामः तदा विसर्गसहितं भवति तदापि पुष्करस्थः स्वर्णघटी इति भवति अन्यत् संयुक्ताक्षरं यदा पुरतः भवति when there is a संयुक्ताक्षर means swa that type swaksha jna combined letters. So before that, when there is a, we usually press it. So that pressing you can hear it here. Pushkarastha swarnaghati. So that's why both look similar sometimes because it is sa. So sometimes there will be a confusion whether that is that we are chanting visarga or we are pressing it. Both are almost the pronunciation seems similar. Okay. Yeah, it's very close. अस्तु सम्पूर्णं श्लोकम् उच्चारयामः पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथो विनायकरतिप्रियः पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथो विनायकरतिप्रियः पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथो विनायकरतिप्रियः अग्रे गच्छामः महालक्ष्मी प्रियतमः महालक्ष्मी प्रियतमः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः सिद्धलक्ष्मी मनोरमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वांगः रमा रमेश पूर्वांगः रमा रमेश पूर्वांगः दक्षिणो मामहेश्वरः दक्षिणो मामहेश्वरः दक्षिणो मामहेश्वरः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वांगो दक्षिणो मामहेश्वरः रमा रमेश पूर्वांगो दक्षिणो मामहेश्वरः रमा रमेश पूर्वांगो दक्षिणो मामहेश्वरः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वांगो दक्षिणो मामहेश्वरः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वांगो दक्षिणो मामहेश्वरः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वांगो दक्षिणो मामहेश्वरः अग्रे गच्छामः
महीवराह वामांगः महीवराह वामांगः महीवराह वामांगः रतिकन्दर्प पश्चिमः रतिकन्दर्प पश्चिमः रतिकन्दर्प पश्चिमः पश्चिमः नास्ति पश्चिमः पश्चिमः अस्तु शकारः पुनः वदति वा रतिकन्दर्प पश्चिमः रतिकन्दर्प पश्चिमः महीवराह वामांगो रतिकन्दर्प पश्चिमः महीवर आमोदमो इदानीं पादः न समाप्तः अस्ति आमोदमोदजननः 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 सप्रमोदप्रमोदनः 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 महीवराह वामांगो रतिकन्दर्प पश्चिमः महीवराह वामांगो रतिकन्दर्प पश्चिमः महीवराह वामांगो रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः आमोदमोदजननः सप्रमोदप्रमोदनः आमोदमोदजननः सप्रमोदप्रमोदनः महीवराह वामांगो रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः महीवराह वामांगो रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः महीवराह वामांगो रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः समेधितसमृद्धश्रीः म्यूट् अस्ति दीक्षिते समेधितसमृद्धश्रीः समेधितसमृद्धश्रीः ऋद्धिसिद्धिप्रवर्तकः रिद्धिसिद्धिप्रवर्तकः रिद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः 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 कान्तिकन्दलिताश्रयः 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 क्षन्तव्यः समेधितसमृद्धश्रीः ऋद्धिसिद्धिप्रवर्तकः समेधितसमृद्धश्रीः रिद्धिसिद्धिप्रवर्तकः समेधितसमृद्धश्रीः रिद्धिसिद्धिप्रवर्तकः अत्र यद्यपि सन्धिः कर्तुं शक्यते सौकर्यमपि भवति तदपि कथमिति अहम् इदानीं विरमामि क्षम्यतां चिन्ता नास्ति चतुष्चक्रं गच्छन्नस्ति अहम् इदानीं विरमामि अस्तु समेधितसमृद्धश्रीर्वृद्धिसिद्धिप्रवर्तक इति वक्तुं शक्यते परन्तु बहूनां तत् क्लेशाय भवति इति कृत्वा विसर्गः एव दर्शितः वस्तुतः सन्ध्यनुसारम् अत्र विसर्गस्य रेफः भवेत् समेधितसमृद्धश्रीर्वृद्धिसिद्धिप्रवर्तकः इति अत्र वयं किञ्चित् वारयन्तः स्मः actually there's a sandhi there's a possibility of sandhi here. That's what I was saying in Sanskritam. Samedhita samruddha shrir riddhi siddhi pravartaka. If you are comfortable, please go ahead with reading that.
Otherwise, we can just split and say Samedhita Samruddha Shrihi Ruddhi Siddhi Pravartaka. Okay. Agre gacchamaha. Datta Saumukhya Sumukhaha. Datta Saumukhya Sumukhaha. Datta Saumukhya Sumukhaha. Kanti Kandalitashrayah. Kanti Kandalitashrayah. Kanti Kandalitashrayah. Samedhita Samruddha Shrir Ruddhi Siddhi Pravartakaha. Samedhita Samruddha Shrir Riddhi Siddhi Pravartakaha. Samedhita Samruddha Shrir Riddhi Siddhi Pravartakaha. Datta Saumukhya Sumukhah Kanti Kandalitashrayah. Datta Saumukhya Sumukhah Kanti Kandalitashrayah. Datta Saumukhya Sumukhah Kanti Kandalitashrayah. Samedhita Samruddha Shrir Ruddhi Siddhi Pravartakaha. Datta Saumukhya Sumukhah Kanti Kandalitashrayah. Samedhita Samruddha Shrir Riddhi Siddhi Pravartakaha. Datta Saumukhya Sumukhah Kanti Kandalitashrayah. Samedhita Samruddha Shrir Riddhi Siddhi Pravartakaha. Datta Saumukhya Sumukhah Kanti Kandalitashrayah. अग्रिमं श्लोकं पश्यामः. अत्र भवत्या एव वक्तव्यमस्ति. मदनावत्याश्रिताङ्घ्रिः. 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 कृतदौर्मुख्यदुर्मुखः. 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 विघ्नसम्पल्लवोपघ्नः. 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 सेवोन्निद्रमदद्रवः. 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 मदनावत्याश्रिताङ्घ्रिः कृतदौर्मुख्यदुर्मुखः. मदनावत्याश्रिताङ्घ्रिः कृतदौर्मुख्यदुर्मुखः. मदनावत्याश्रिताङ्घ्रिः कृतदौर्मुख्यदुर्मुखः. विघ्नसम्पल्लवोपघ्नः सेवोन्निद्रमदद्रवः. विघ्नसम्पल्लवोपघ्नः सेवोन्निद्रमदद्रवः. विघ्नसम्पल्लवोपघ्नः सेवोन्निद्रमदद्रवः. मदनावत्याश्रिताङ्घ्रिः कृतदौर्मुख्यदुर्मुखः. विघ्नसम्पल्लवोपघ्नः सेवोन्निद्रमदद्रवः. मदनावत्याश्रिताङ्घ्रिः कृतदौर्मुख्यदुर्मुखः. विघ्नसम्पल्लवोपघ्नः सेवोन्निद्रमदद्रवः. मदनावत्याश्रिताङ्घ्रिः कृतदौर्मुख्यदुर्मुखः. विघ्नसम्पल्लवोपघ्नः सेवोन्निद्रमदद्रवः. समीचीनम्. अत्र वयं स्थगयामः. 50 श्लोकाः सञ्जाताः. यदि प्रश्नाः सन्ति चेत् इदानीं प्रश्नार्थम् अवकाशं कल्पयामः. तत्र अस्माकं गणेशवर्यः एकं प्रश्नं कृतवान्. आदौ चैट् मध्ये आसीत्. द्वितीयकक्षायां 9 श्लोके स्वं वा स्वकं वा इति तस्य जिज्ञासा आसीत्. तत्र उभयविधः अपि पाठः अस्ति. अतः यत् सौकर्यं भवति तं पाठम् उच्चारयितुं
शक्नुमः यथा दर्शयिष्यामि अहं तेन सौकर्यं स्यात् भवताम्। अयं श्लोकः पृष्टः आसीत्। कथं नाम्नां सहस्रं स्वम् इति सहस्रं स्वकम् एतद्वा एतद् नवम इति भाति नवमम् इति उक्तवान् इति कः श्लोकः गणेशवर्य किञ्चित् अहं भवन्तम् अन्म्यूट् करोमि भवान् प्रष्टुमर्हति। गणेशवर्य स्वकीयं प्रश्नम् उपस्थापयति वा? हेलो। हाँ, श्रूयते। हेलो, नमस्ते गुरुजी। नमस्ते गणेश जी, वदतु। This first sloha kadan, the anuswara usage, how that is to be done? Kadan namnam or katham? Both are fine. Katham namnam is also fine. Katham namnam is also fine. Likewise, swam or swang, same verse, same line. Yes, same line. Okay. Swang Ganesha is also fine. Swam Ganesha is also fine, because when there are two padas, then this rule is what do you say? Vikalpena bhavati. Vikalpa shabdasya katham exceptional. This is not compulsory rule. Okay. So you can say either Swang Ganesha, Kathan Namnam Sahasram Swang Ganesha Upadishtavan. This is also fine. Katham Namnam Sahasram Swam Ganesha Upadishtavan. This is also fine. Guruji, you are explaining two padam. What is that? You are just why that is exceptional here? Both can be used here. Anuswara we can. Yes, both Anuswara can also be used. Anuswara say Padasavarna can also be used, because there is one rule Padantadva. Padantadva. Okay. That rule says that that's Vikalpa. When it is Padanta, when Anuswara comes in Padanta, after that, if you have any Yai Varna, you know Vyakarana? Yes. Like a bit of Vyakarana. So in that case, when there is Yai Varna, after Yai will come. Yeah. Anuswara is Yai Parasavarna. No? If Anuswara is in Padanta, then that Parasavarna becomes Vikalpa. Okay, Guruji, one more question. Yesterday you are telling Inha you have to pronounce. Where and all that is to be? Inha. Actually, it is written as Ihna. Yes. Where and all? So what? Where so you have to follow? Usually whenever there is Hakara and Panchama Varna. Okay. Like Brahma, Vanhi. Okay. No other words we get usually. Only Nakara, Hakara, Makara, Hakara we get. Okay. Everywhere else we will say Hwa. Yeah. Ahvayati. Ahvayati. Yeah. It's only about fifth Varna. Okay. Dhanyavad Guruji. Yeah. Thank you. Janhavi. Okay. Someone has asked in chat whether it is Jahnavi or Janhavi. It's Janhavi. There is still Vada, whether it's Jahnavi or Janhavi or Brahma or Brahma. But majority of the scholars accept this part, Brahma. They give some reasons also for that. Anyaha jignasa santiva. Hastamunnayantu. You can raise your hands. We'll take the questions. Or you can write a mail to me if you have any question. My mail ID is shurpakarna.vyoma
@gmail.com. Okay, I will type that email ID so that in case if you have any question, you can just write it to me. So this is my email ID. You can see my email ID. Analysts eva iti. Oh, तथा अस्ति वा? Ah. So how can I show it? So I will Everyone just iti. Tatra. everyone अस्ति वा? Everyone iti? Ah. Everyone. Okay. एषा मम ईमेल आईडी अस्ति। जिज्ञासाः सन्ति चेत् भवन्तः अत्र प्रेषयितुं शक्नुवन्ति। यथा समयं यथा मति उत्तरं दास्यामि। अस्तु तर्हि अत्र अद्य स्थगयामः। सन्ति वा जिज्ञासाः? Any other questions? No. In that case, we'll stop here. Dikshite? आदिमं श्लोकं उच्चारयति वा? आम्। हस्तीन्द्राननमिन्दुचूडमरुणच्छायं त्रिनेत्रान्वितम् आश्लिष्टं प्रियया सपद्मकरया स्वाङ्कस्थया सन्ततम् बीजापूरगदाधनुस्त्रिशिखयुक्चक्राब्जपाशोत्पलव्रीह्यग्रस्वविषाणरत्नकलशान् हस्तैर्वहन्तं भजे। श्री महागणाधिपतये नमः। सर्वेपि यावद्वयं पठितवन्तः तस्य अभ्यासं कुर्वन्तु। अग्रे यत् पठिष्यामः तस्यापि अभ्यासं कृत्वा आगच्छन्तु। 15 श्लोकानां 30 श्लोकानाम् अभ्यासं कृत्वा आगच्छन्तु। तेन शनिवासरस्य भानुवासरस्य च वयं सारल्येन अभ्यासं कर्तुं शक्नुमः। अस्तु, पुनर्मिलामः। शुभवासरः।